नित्यस्तमितभेदम् इत्यत्र देवमनुष्यादिप्रकृतिपरिणामविशेषसंश्लिष्टस्यापि आत्मनः स्वरूपं तद्गतभेदरहितत्वेन तद्भेदवाचि देवादिशब्द अगोचरं ज्ञानसत्तैकलक्षणं प्रसंवेद्यं योगयुङ् मनसः न गोचरः इत्युच्यते इति अनेन न प्रपञ्चापलापः। अद्वैतिभिः पूर्वपक्षे उक्तानि श्रीविष्णुपुराणपद्यानि एकैकशः अनुद्य तथैव गीतावचनान्यपि अनुद्य समतरीत्या व्याख्यानं कुर्वन्ति। नित्यस्तमितभेदं यत् सत्तामात्रम् अगोचरम् वचसामात्मसंवेद्यं तज्ज्ञानं ब्रह्मसंज्ञितम् इति श्लोकः उक्तः। तत्र नित्यस्तमितभेदम् इत्यनेन देवमनुष्यादि भेदरहितत्वम् उच्यते। इदानीं जीवः संसारकाले देवमनुष्यादि प्रकृतिपरिणामविशेषरूपभेदसंश्लिष्टः वर्तते। तथापि आत्मनः स्वरूपं तद्गतभेदरहितमेव। आत्मनि देवत्व मनुष्यत्वादिभेदः नास्ति। नित्यस्तमितभेदं यत् सत्तामात्रं नाम ज्ञानसत्तैकलक्षणं ज्ञानसत्तैकस्वरूपं ज्ञानस्वरूपम् इत्यर्थः। अगोचरं वचसां देवमनुष्यादि शब्दाः ये भवन्ति तेषां शब्दानाम् अयम् आत्मा गोचरः नास्ति। जीवात्मा स्वरूपतः देवः मनुष्यः तिर्यक् इति नोच्यते, न वक्तुं शक्यते। देवमनुष्यादि वाचकशब्दाः एव भेदवाचकशब्दाः। तच्छब्दवाच्यत्वं जीवस्वरूपस्य नास्ति। आत्मसंवेद्यं सुप्रकाशम् तज्ज्ञानं ब्रह्मसंज्ञितम् इत्यनेन ब्रह्मस्वरूपं यत् ज्ञानं नाम शुद्धजीवस्वरूपम्। ब्रह्मशब्दः जीवे प्रयुज्यते, मुक्तात्मने प्रयुज्यते इति पूर्वे उक्तम्। तत्र ब्रह्माख्यं पूर्वं मूर्तञ्च ते रूपे ब्रह्मणस्तस्य तत्र अक्षरं तत्परं ब्रह्म इत्यत्र उक्तम्। अक्षरं तत्परं ब्रह्म इत्यत्र ब्रह्मशब्देन जीवात्मा उक्तः, मुक्तात्मा उक्तः। तदेव अत्र ब्रह्मशब्देन उच्यते। ससंवेद्यं योगयुङ् मनसः न गोचरम् इत्यस्ति। अस्मिन् श्लोके अयं विषयः नास्ति। योगयुङ् मनसः नाम योगयुक् यः योगम् आरब्धवान् सः योगयुक् प्रक्रान्तयोगः इति टीका। यः योगम् आरब्धवान् तस्य तन्मनसः शुद्धात्मस्वरूपं न गोचरम् इति। अत्र कुत्रापि प्रपञ्चापलापः न दृश्यते। कथमिदम् अवगम्यते? अत्र प्रपञ्चापलापः नास्ति इति कथं वक्तुं शक्यते चेत् अस्मिन् प्रकरणे श्रीविष्णुपुराणे संसारैकभेषजतया योगः उक्तः। योग अवयवाः भवन्ति 8। यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधयः ते अवयवाः। तत्र योगावयवाः प्रत्याहारपर्यन्तम् उक्ताः। अनन्तरं धारणा वर्तते। 6ठम् अङ्गं। धारणासिद्ध्यर्थं किं कर्तव्यं? शुभाश्रयः अपेक्षितः। शुभाश्रयो नाम हेयप्रत्यनेकम् आलम्बनम्।
दिव्यमङ्गलविग्रहः इत्यर्थः। शुभाश्रयः यदि भवति ते प्रत्यनेक दिव्यमङ्गलविग्रहः यदि भवति तदानीमेव धारणा फलप्रदा वर्तते। यदि अन्यान्यपदार्थानां धारणा क्रियते चेत् कोऽपि लाभः नास्ति। तदर्थं धारणासिद्ध्यर्थं यमः नियमः प्राणायामः प्रत्याहारः एतावत्पर्यन्तं शुभाश्रयस्य आवश्यकता नास्ति। ततः परं शुभाश्रयः अस्ति चेदेव धारणा अनन्तरं ध्यानं समाधिः सर्वं भविष्यति। तत्र तदर्थं किं कर्तव्यं? शुभाश्रयः वक्तव्यश्चेत् ब्रह्मणः मूर्तामूर्तरूपशक्तिद्वयम् उच्यते। शक्तिशब्दाध्येयम् मूर्तामूर्तप्रपञ्चः उच्यते। मूर्तम् अमूर्तम् इति शक्तिद्वयमपि तृतीयशक्तिरूपया अविद्यया तत्र संवृतं भवति। प्रधानञ्च पुमांश्चैव सर्वभूतात्मभूतया विष्णुशक्त्या महाबुद्धे वृतौ इत्युक्तम्। तदनन्तरं मूर्तम् अमूर्तम् तद् वेष्टनशक्तिः एतत् त्रयम् उक्तं चेत् तदनन्तरं किम् उक्तम्? एकैकस्य स्वभावः उक्तः। मूर्तशब्देन अचिन्मिश्रं क्षेत्रज्ञ जातम् उक्तम्। अचिन्मिश्रं संसारे क्षेत्रज्ञ जातम् उक्तम्। तत् अशुभम्। तस्य धारणा कर्तव्या वा? शुभाश्रयः अपेक्षितः। अपेक्षिते शुभाश्रये सति तत्र मूर्ताख्यविभागं भावनात्रयान्वयात् अशुभम् इत्युक्त्वा भावनात्रयस्य अन्वयात् तस्य अशुभत्वं भवति। कस्य अशुभत्वं भवति? मूर्तस्य अशुभत्वं भवति। यत्र भावनात्रयम् इत्यस्य व्याख्यानं कृतं ब्रह्मभावना उभयभावना इति। अत्र श्रुतप्रकाशिकायां नास्ति अशुद्धास्ते समस्तास्तु इति कश्चित् श्लोकः अत्र उच्यते। ब्रह्मभावना कर्मभावना उभयभावना इति भावनात्रयम्। अत्र एवमस्ति सनन्दनादयो ब्रह्मन् ब्रह्मभावनया युताः कर्मभावनया च अन्ये देवाद्याः स्थावराः वराः हिरण्यगर्भादिषु च ब्रह्मकर्मात्मिका द्विधा इति एकः श्लोकः अत्र व्याख्याने उपात्तः। सनक सनन्दनादयः एते तु ब्रह्मणो मानसपुत्राः तेषां ब्रह्मभावनैव वर्तते। अस्माकं सर्वेषां देवादीन् आरभ्य सर्वेषां कर्मभावना वर्तते। हिरण्यगर्भस्य तावत् उभयभावना वर्तते। हिरण्यगर्भात्
उभयभावना यथा हिरण्यगर्भः सृष्ट्यादिषु भगवतः उपकरोति अतः तस्य उभयभावना अपेक्षिता। एतत् सर्वम् उक्त्वा अशुद्धास्ते समस्तास्तु तदेव अत्र वदति भावनात्रयान्वयात् अशुभं क्षेत्राज्ञाः सर्वेपि अशुभाः तेषां धारणा न कर्तव्या। द्वितीयः वर्तते अमूर्तम् इति तस्य कर्माख्य अविद्या तु नास्ति सः अचिद्वियुक्तः एव ज्ञानैकाकारः एव परन्तु निष्पन्नयोगिध्येयतया योगैः मनसः अनालम्बनतया तस्य किं भवति क्षेत्रज्ञरूपं यत् मूर्तं तत् अशुद्धं तस्य शुभाश्रयत्वं नास्ति। शुभाश्रयत्वमिति लौकिक उदाहरणं वदामि सुलभतया भगवन्मूर्तिः शुभाश्रयः वेङ्कटेशस्य मूर्तिः शुभाश्रयः परन्तु बहवः पदार्थाः लोके दृश्यन्ते एते सर्वे शुभाश्रयः न भवन्ति तर्हि शुभाश्रयत्वं क्षेत्रज्ञस्य नास्ति अमूर्तस्य भवितुम् अर्हति किल। यथा निष्पन्नयोगी ध्येयते निष्पन्नयोगः कश्चित् निष्पन्नो योगी तस्य अमूर्तं स्वरूपं ध्यातुं योगी परन्तु योगैः मनसः तद् आलम्बनं न भवति तत्र स्वतःशुद्धिर्नास्ति एतावत्कालपर्यन्तं मुक्तात्मा एतावत्कालपर्यन्तं मुक्तात्मा अशुद्धः किल आसीत् अतः तस्य स्वतःशुद्धिर्नास्ति अतः किं कर्तव्यं शुभाश्रयत्वं तस्यापि नास्ति। अर्थः निष्पन्नयोगिध्येयत्वम् अस्ति योगिं मनसः तत् आलम्बनं न भवति तस्यापि ध्येयत्वं नास्ति शुभाश्रयत्वं नास्ति। तर्हि परशक्तिरूपम् इदम् अमूर्तम् अपरशक्तिरूपं क्षेत्रज्ञाख्यमूर्तं च परशक्तिरूपस्य आत्मनः क्षेत्रज्ञतापत्ति हेतुभूत तृतीय शक्याख्य कर्मरूप अविद्या चेत् एतत् शक्तित्रयाश्रयः भगवदसाधारणम् इति। तर्हि किं रूपम् अस्माभिः अत्र आश्रयणीयम् इति चेत् परशक्तिः अमूर्तम् अपरशक्तिः क्षेत्रज्ञशक्तिः एतत् द्वयं वर्तते तत्र क्षेत्रज्ञत्वापत्ति हेतुभूत अविद्या कर्मसंज्ञान्या इत्युक्तम्। एतत् त्रित्रयम् एतत् शक्तित्रयाश्रयः भगवतः मूर्तिविशेषः कस्य वर्तते आदित्यवर्णम् इत्यादि वेदान्तसिद्धं मूर्तरूपं शुभाश्रयः इत्युक्तम्। कोऽर्थः इति चेत् पूर्वं तावत् मूर्तं शुभाश्रयः नास्ति इत्युक्तम् अमूर्तं शुभाश्रयः नास्ति इत्युक्तम्। इदानीं किम् उच्यते यदुभयम् अविद्या च इति एतत् शक्तित्रयं भगवदसाधारणे दिव्यमङ्गलविग्रहे वर्तते तदेव शुभाश्रयः इति उच्यते। एवञ्च परिशुद्ध आत्मस्वरूपस्य शुभाश्रयत्व अनर्हतां वक्तुं प्रत्यस्तमिदं वेद इत्युक्तम्। अयं श्लोकः परिशुद्धात्मविषयकः। दिव्यमङ्गलविग्रहे वर्तते इत्युक्ते कोऽर्थः कर्म कथं दिव्यमङ्गलविग्रहे कर्म अस्ति इति नोच्यते। सर्वं भगवतः शरीरमिति तत्र इदानीं वदति तत्रैव उपपादनं क्रियते अनन्तरम् अस्पष्टं भवति चेत् गच्छतु। न तद् योगयुजा शक्यं नृप चिन्तयितुं यतः योगयुजा चिन्तयितुं न शक्यम् इत्युक्तम्। द्वितीयं विष्णुसंज्ञस्य योगिध्येयं महामते द्वितीयं नाम अमूर्तं विष्णुसंज्ञस्य
विष्णुसंज्ञस्य द्वितीयं यद्रूपं योगिध्येयं निष्पन्नयोगिध्येयं समस्ताः शक्तयश्चैताः नृप यत्र प्रतिष्ठिताः तद्विश्वरूपवैरूप्यं रूपम् अन्यधरेर्महत् समस्ताः शक्तयश्च एताः नृप यत्र प्रतिष्ठिताः तत् विश्वरूप वैरूप्यं नाम विलक्षण सन्निवेशयुक्तम् इत्यर्थः। विलक्षण सन्निवेशयुक्तं तत् हरेः अन्यद्रूपम् इत्युच्यते इति च वदति। अत्र इति च वदति तथा चतुर्मुख सनक सनन्दनादीनां जगदन्तरवर्तिनाम् अविद्यावेष्टितत्वेन शुभाश्रयता अनर्हताम् उक्त्वा एते सर्वेपि जगदन्तरवर्तिनः अतः शुभाश्रयता अर्हता तत्र नास्ति। बद्धानामेव कश्चित् पश्चात् अत्र चतुर्मुखः उभयभावनान्वितः सनकसनन्दादयः ब्रह्मभावनान्वितः तथापि सर्वेषामपि अविद्यावेष्टितत्वम् अस्ति इति कृत्वा शुभाश्रयत्वं नास्ति। अस्तु मुक्तानां भवति वा इति चेत् बद्धानामेव पश्चात् योगेन उद्भूतबोधानां स्वस्वरूपापन्नानां च स्वतःशुद्धिविरहात् भगवता शौनकेन शुभाश्रयता निषिद्धा। तत्र बद्धानामेव पश्चात् योगेन उद्भूतबोधानां स्वस्वरूपापन्नानां च स्वस्वरूपं नाम आविर्भूतस्वरूपं मुक्तत्वम् आपन्नानां च स्वतःशुद्धिर्नास्ति एतावत्कालपर्यन्तम् अशुद्धः किल। अतः भगवता शौनकेन एवम् उक्तं शुभाश्रयत्वं नास्ति। आब्रह्मस्तमपर्यन्ताः जगदन्तर्व्यवस्थिताः प्राणिनः कर्मजनितसंसारवशवर्तिनः यतस्ततो न ते ध्याने ध्यानिनाम् उपकारकाः न भवन्ति अविद्यान्तर्गताः सर्वे ते हि संसारगोचराः। अस्तु पश्चादुद्भूतबोधाश्च ध्यानेनैव उपकारकाः पश्चादुद्भूतबोधाः ये भवन्ति मुक्ताः तेऽपि ध्यानेनैव उपकारकाः तेऽपि ध्याने उपकारकाः न भवन्ति। कुतः नैसर्गिको न वै बोधः तेषामपि अन्यतो यतः एतावत्पर्यन्तं तेषां बोधः नासीत् किल तेषामपि अन्यतः एव बोधः भवति। तस्मात् तदमलं ब्रह्म निसर्गादेव बोधवत् परब्रह्मणः अत्र ब्रह्मशब्दः विष्णुपरः तत्र ब्रह्मैव निसर्गादेव स्वभावादेव बोधवत् भवति इति तदेव तत्र अस्माभिः चिन्तनीयम्। विष्णोः स्वरूपं स्वासाधारणमेव शुभाश्रयः इत्युक्तम्। अतः अत्र न भेदापलापः प्रतीयते। अत्र कश्चित् प्रश्नः भवति मूर्तम् इत्यनेन अचिन्मिश्रः क्षेत्रज्ञः उक्तः अमूर्तम् इत्यनेन चिन्मिश्रः मुक्तात्मा उक्तः। चिन्मिश्रः मुक्तात्मा चित्स्वरूपः मुक्तात्मा उक्तः शुद्धचित्स्वरूपः मुक्तात्मा उक्तः। एतयोः तावत् शुभाश्रयत्वं नास्ति। एतत् शक्तिद्वय अविद्याख्य तृतीय शक्ति एतत् तृतयान्वितं यत् भगवतः दिव्यस्वरूपं तदेव शुभाश्रयः इत्युक्तम्। तत्र भवतः कः प्रश्नः तत्र अस्य तु शुभाश्रयत्वं नास्ति इत्युच्यते भगवत्स्वरूपस्य शुभाश्रयत्वम् इत्युक्ते अस्यैव शुभाश्रयत्वं नास्ति इत्युक्तौ कथम् अस्य शुभाश्रयत्वं नास्ति इत्युक्तम्। भगवत्स्वरूपस्य शुभाश्रयत्वम् इत्युच्यते भगवत्स्वरूपम् एतदपेक्षया भिन्नं तु भवता नोक्तं ज्ञायते वा। अतः एवं वक्तव्यम् मूर्तस्वरूपमस्ति किल मूर्तशब्देन क्षेत्रज्ञस्वरूपम् उच्यते। मूर्तशब्देन क्षेत्रज्ञस्वरूपम् उच्यते। तथैव भगवतः अपि एक मूर्तस्वरूपं वर्तते।
दिव्यमङ्गलविग्रह तथैव अमूर्तस्वरूपम् इत्यनेन मुक्तस्वरूपम् उच्यते भगवतः अपि एकम् अमूर्तस्वरूपम् उच्यते अतः एवं वक्तव्यम् भगवतः एतद् दिव्यमङ्गल स्वरूपं वर्तते तत्र मूर्तामूर्तशक्त्याश्रितत्वम् आश्रयत्वं वर्तते इति अत्र उत्तमस्वामिनां व्याख्यानं वर्तते। मूर्तस्वरूपं यथा क्षेत्रज्ञ शरीरं परमात्म विग्रह इति द्वेधा तथा अमूर्तमपि मुक्तस्वरूपं परमात्मस्वरूपं चेति द्विविधमस्त्येव। तत्र मुक्तस्वरूपग्रहणे पूर्वं पश्चाच्च शक्तिशब्दव्यपदेशो घटते। परमात्मनेव स्वं प्रति शक्तित्वायोगात् सर्वशक्ति आश्रयतया तद्दिव्यमंगल विग्रह कथनमपि तदैव घटते। पूर्वं देवादिभेद प्रस्तावात् प्रत्यस्तमित भेदमिति तद्भेद निषेध तच्छुद्ध स्वरूपे समंजसः। तथा च एवं गृहीतमस्ति मूर्तामूर्त शब्देन क्षेत्रज्ञातयः स्वीक्रियन्ताम् परन्तु तत्र अशुद्धत्वम् उक्त्वा भगवत्स्वरूपम् एव स्वीकर्तव्यं तदेव इत्युक्तौ दोषः नास्ति। परन्तु किम् उक्तम् एतत् शक्तित्रयाश्रयः भगवदसाधारणम् आदित्यवर्णम् इति श्रुतिप्रसिद्धम् इत्युक्तम्। एतत् शक्तित्रयाश्रयः इति कथनेन किम् आयाति मूर्तामूर्तशक्तित्रयाश्रयः इति कथनेन भगवद्दिव्यमंगल विग्रहे एतत् शक्तित्रयम् अस्ति इत्यायाति। तत्र शक्तित्रयपदेन एतदेव इत्युच्यते तर्हि तु स एव दोषः भविष्यति। अतः तत्र अमूर्तस्वरूपम् अन्यत् शुभाश्रयत्वेन निषिध्यमानम् अमूर्तस्वरूपम् एकम् भगवत दिव्यमंगल विग्रहान्तर्गत अमूर्तस्वरूपम् अन्यत् इति उत्तमस्वामिभिः लिखितम्। मम तु एवं भाति मूर्तामूर्तस्वरूपं तु उक्तम् कर्म रूप अविद्यापि उक्ता। एतत् वस्तुत्रयं स्वतः अशुभं स्वतः अशुद्धम् इत्यत्र विचारः नास्ति। परन्तु एतत् त्रितयमपि भगवद्दिव्यमङ्गलाश्रितम् इति कथने तत्र मूर्तद्वैविध्यम् अमूर्तद्वैविध्यं न वक्तव्यमिति भाति। इदमेव मूर्तं शुभाश्रयः न इति उच्यमानं मूर्तं भगवद्दिव्यमंगल विग्रह आश्रितं वर्तते इति कृत्वा तद् भगवद्दिव्यमंगल विग्रह शुभाश्रयः। कोऽर्थः इति चेत् एतेषां शुभाश्रयत्वं नास्ति तदाश्रयभूतः दिव्यमंगल विग्रहः शुद्धः इत्युच्यते खलु। तत्र द्वैविध्यं किमर्थं वक्तव्यम्? परन्तु तत्र पुनः अस्ति किल आदित्यवर्णम् इत्यादि वेदान्तसिद्धं मूर्तरूपं शुभाश्रयः इत्युक्ते। तदेव मूर्तरूपं शुभाश्रयः इत्युक्तं किल। तर्हि बद्धस्य मूर्तरूपम् अन्यत् तदेव मूर्त इति शब्दः प्रयुज्यते तावदेव। भगवद्विग्रहे मूर्त इति शब्दः प्रयुज्यते। उत्तमस्वामिभिः किम् उक्तं तत्र भगवद्विग्रहे अमूर्तमपि अस्ति। मूर्तरूपम् इति भगवता भाषितं तथा अमूर्तमपि मुक्तस्वरूपं परमात्मस्वरूपं च द्विविधम् अस्त्येव इत्युच्यते। तत् किमर्थं वक्तव्यम् इति मम अभिप्रायः।
अस्य नामकरणं क्रियते मूर्तम् इति। इदानीम् अस्माकं शरीरमस्ति, इदं शरीरं तावत् प्राकृतं, जगत्सर्वं शरीरन्ते इति उच्यते। भगवतः जगत्सर्वं शरीरम् इति उच्यते। तच्छरीरं तत्रापि शरीरशब्दप्रयोगः वर्तते, परन्तु एतादृश लक्षणानि तत्र सन्ति वा? न सन्ति किल। शरीरमिति व्यवहारः क्रियते किल, तद्वत् मूर्तमिति व्यवहारः क्रियते, तावदेव। अस्तु, ज्ञानस्वरूपम् अत्यन्त निर्मलं परमार्थतः अर्थस्वरूपं पश्यन्तः भ्राम्यन्ते मोहसंप्लवे इति किल श्लोकः तत्र। तमेवार्थस्वभावेन स्वरूपेण भ्रान्तिदर्शनतस्थितमिति वा। ज्ञानस्वरूपम् इत्यत्रापि ज्ञानव्यतिरिक्तस्य अर्थजातस्य कृत्स्नस्य न मिथ्यात्वं प्रतिपाद्यते। ज्ञानस्वरूपम् अत्यन्त निर्मलं परमार्थतः तमेवार्थस्वरूपेण भ्रान्तिदर्शनतः स्थितम् इति अस्ति। तत्र ज्ञानस्वरूपमेव वस्तु सत्यम् अर्थस्वरूपेण पश्यन्ति इति तस्य अर्थवर्णनं कृतम्। तत्र वदति एवम् अर्थवर्णनं न कर्तव्यम्। अत्र ज्ञानव्यतिरिक्तस्य अर्थजातस्य कृत्स्नस्य न मिथ्यात्वं प्रतिपाद्यते। ज्ञानस्वरूपः अयम् आत्मा, तस्य देवमनुष्यादि अर्थाकारेण अवभासा भ्रान्तिः इत्युच्यते। शुक्तिकायाः रजततया अवभासः भ्रान्तिरित्युक्ते जगति कृत्स्नं रजतं मिथ्या इति वक्तुं शक्यते वा? अर्थः सर्वं मिथ्या इति वक्तुं शक्यते वा? ज्ञानस्वरूपम् आत्मानं देवत्वाद्याकारेण यदि पश्यामः तदानीं भ्रान्तिः इत्युक्तम्। शुक्तिं रजतत्वेन जानाति चेत् भ्रान्तिः, अतः रजतमेव लोके मिथ्या इति वक्तुं न शक्यते किल। जगद्ब्रह्मणोः सामानाधिकरण्येन ऐक्यप्रतीतेः इति अनन्तरं प्रश्नः। जगद्ब्रह्मणोः सामानाधिकरण्येन ऐक्यं प्रतीयते। तत्र ब्रह्मणः ज्ञानस्वरूपस्य अर्थाकारता भ्रान्तिः इत्युक्तौ अर्थं सर्वं मिथ्यैव, अर्थः सर्वं मिथ्यैव। कथं जगद्ब्रह्मणोः सामानाधिकरण्येन ऐक्यं जातम्। ब्रह्मणः अर्थरूपेण जगद्रूपेण ज्ञानं भ्रान्तिः इत्युक्तौ किं लभ्यते? अर्थः सर्वोऽपि भ्रान्तिसिद्धः। सामानाधिकरण्येन ऐक्यम् अवगतम्। ऐक्ये अवगते द्वयोर्मध्ये एकं तु सत्यम् अपरं तु असत्यम्। किं सत्यम्? ब्रह्मैव सत्यं, जगदसत्यम्। कुतः? ब्रह्मणः ज्ञानस्वरूपस्य अर्थाकारत्वं भ्रान्तिः इत्युच्यते। अर्थाकारत्वं भ्रान्तिरित्युक्तौ कः अंशः भ्रान्तः इति ज्ञातम्। तर्हि अर्थजातस्य कृत्स्नस्य मिथ्यात्वम् अवगम्यते इति चेत् तदसत् अस्मिन् शास्त्रे परस्य ब्रह्म विष्णुः निरस्त अज्ञानादि निखिलदोषगन्धस्य समस्तकल्याणगुणात्मकस्य महाविभूते प्रतिपन्नतया तस्य भ्रान्तिदर्शनासम्भवात् भगवतः कथं भ्रान्तिदर्शनं भवति? अस्मिन् शास्त्रे श्रीविष्णुपुराणे भगवतः तावत् तत्र कथं भ्रान्तिः भवितुमर्हति? सामानाधिकरण्येन ऐक्यप्रतिपादनं भवति इति चेत् तत्र वदति बाधे सामानाधिकरण्यमिति, बाधार्थ सामानाधिकरण्यमिति वदति। चोरः स्थाणुः इत्यत्रैव किं कृतं? सामानाधिकरण्यं तत्त्वमसि जगच्च सः सर्वं खल्विदं ब्रह्म इत्यादौ वर्तते। तत् बाधार्थसामानाधिकरण्यम् इत्युक्तम्। बाधार्थसामानाधिकरण्यं नाम बाधायां सामानाधिकरण्यम्। अत्र सामानाधिकरण्यं चतुर्धा अद्वैतिभिरुक्तं। व्याप्तेश्च समञ्जसमिति सूत्रव्याख्याने चतुर्विधं अध्यारोप अपवाद न्यायेन विशेषणविशेष्यभावेन बाधायां
एवं सामानाधिकरण्यं चतुर्थः उक्तमस्ति। तत्र तत्त्वमसि इत्यत्र सर्वं खल्वेदं ब्रह्म इत्यत्र बाधायां सामानाधिकरण्यम्। उदाहरणं वदामि वा? बाधायां सामानाधिकरण्यम् इति ज्ञातं वा? रज्जुसर्पः इति लोक उदाहरणं। चोरस्थाणुः, तत्र कश्चित् स्थाणुः दृष्टः, अनन्तरम् अनेन किं कृतं, चोरः इति चिन्तितं। कश्चित् अन्यः वदति चोरस्थाणुः, त्वया चोरत्वेन अभिमतः यः पदार्थः सः स्थाणुरेव। तत्र अद्वैतिभिरुक्तं चोरशब्दस्य चोरत्व अभिमानविषयः अर्थः, स्थाणुशब्दस्य स्थाणुशब्दस्य चोरभिन्नः इत्यर्थः। चोरत्वेन अभिमतः चोरभिन्नः इति अर्थवर्णनं क्रियते। तत्र एकस्य शब्दस्य निवृत्तिलक्षणम्, अपरस्य शब्दस्य अधिष्ठानलक्षणम्। चोरत्वेन अभिमानविषये लक्षणम् चोरशब्दस्य अधिष्ठानलक्षणम्, अपरस्य शब्दस्य निवृत्तिलक्षणम्, स्थाणुशब्दस्य चोरत्वाभावे लक्षणम् इति वदन्ति। तद्वत् सर्वं खलु इदं ब्रह्म इति समीचीनम् उदाहरणम्। राजा राष्ट्रम्, रामभूतं जगदभूत्, रामे राज्यं प्रशासति, रामो रामो रामीति प्रजानाम् अभवन् कथाः, रामभूतं जगदभूत्, रामे राज्यं प्रशासति इत्यस्ति किल। तादृशस्थले एव चोरस्थाणुः इत्यत्र अस्माभिः निर्विशेषपदार्थप्रतिपादनं न स्वीक्रियते। प्रकृतेऽपि सर्वं खल्विदं ब्रह्म इत्यत्र एवं चोरस्थानन्यायः नाङ्गीक्रियते अस्माभिः। तदेव भाष्यकारैः वक्ष्यते अधिष्ठानलक्षण निवृत्तिलक्षणे इत्यादयः त एव दोषाः इति अग्रे वक्ष्यते। तत् स्मारयति। अतः बाध असहं नाम बाधासहम् इति अर्थः। तत्र बाधं न सहते इति बाधासहम्। एवं बाधं न सहते टीकायाम् उक्तं न केवलम् आकारद्वये अन्यतरबाधनिरपेक्षमपि सामानाधिकरण्यं भवति। बाधनिरपेक्षमपि बाधं न सहते। बाधं न सहते इत्यस्य कोऽर्थः? तत्र बाधा इति त्वया उक्तं किल, तत् सः बाधा अस्माभिः नोच्यते इत्यर्थः। अन्यथा सामानाधिकरणलक्षणहानिः। आकारस्य यदि त्यागः क्रियते तर्हि सामानाधिकरणलक्षणहानिः। बाधासहम् अविरुद्धं चेत् अनन्तरमेव उपवादिष्यते। अतः अयमपि श्लोकः न अर्थस्वभावस्य बाधकः। तथा हि यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्त्वयं कमितं विशन्ति तद्विजिज्ञासस्व तद्ब्रह्म इति जगज्जन्मादिकारणं ब्रह्मेत्यवसिते सति। तथा हि यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्त्वयं कमितं विशन्ति तद्विजिज्ञासस्व तद्ब्रह्म इति जगज्जन्मादिकारणं ब्रह्मेति अवसिते सति। इतिहासपुराणाभ्यां वेदं समपब्रह्मयेत् बिभेति अल्पश्रुताद् वेदः मामयं प्रतरिष्यति। वेदः बिभेति अल्पश्रुतात्, अल्पं श्रुतं येन, अथवा अल्पा श्रुतिः श्रुतम् इत्यस्य श्रुतवान् इत्यर्थः। तत्र ज्ञानार्थकशब्दस्थले कृतप्रत्ययः आश्रयार्थे भवति। गतः, बुद्धः इत्यादि। अल्पश्रुतात् पुरुषात् वेदः बिभेति। किं बिभेति? माम् अयं प्रतरिष्यति इति। अतः इतिहासपुराणाभ्यां वेदस्य उपब्रह्मणं कार्यम्। उपब्रह्मणं नाम विदितसकलवेदतदर्थानां स्वयोगमयिम साक्षात्कृतवेदतत्त्वार्थानां
वाक्यैः स्वावगत वेदवाक्य अर्थ विशदीकरणं व्यक्तीकरणं स्वावगत वेदवाक्यार्थ व्यक्तीकरणं विदित सकल वेद तदर्थानां वेदाः तदर्थाश्च सर्वे विदिताः विदित वेद सकल तदर्थानां स्वयोग महिम साक्षात्कृत वेद तत्वार्थानां स्वयोग महिम साक्षात्कृत वेद तत्वार्थाः ते तादृशाः ये वर्तन्ते तेषां वाक्यैः मन्वादीनां वाक्यैः स्वावगत वेदवाक्यार्थ व्यक्तीकरणम् स्वावगत वेदवाक्यार्थ व्यक्तीकरणते उपब्रह्मणम् उपब्रह्मणं नाम विदित सकल वेद तदर्थानां स्वयोग महिम साक्षात्कृत वेद तत्वार्थानां वाक्यैः स्वावगत इत्यस्ति किल तत्र प्रथमस्वशब्दः मन्वादिपरः तादृशानां वाक्यैः मन्वादीनां वाक्यैः स्वावगत वेदवाक्यार्थ व्यक्तीकरणम् इत्यस्ति किल तत्र द्वितीय स्वशब्दः श्रोतृपरः उपब्रह्मणं नाम अनधीत शाखान्तरार्थैः सह अधीत शाखार्थ निष्कर्षः इत्यपि टीकायां वर्तते समीचीनम् इतिहासपुराणाभ्यां वेदं समुपब्रह्मयेत् इत्यस्ति किल उपब्रह्मणमिति इतिहासपुराणयोः प्रयोगः वर्तते परन्तु अत्र उपब्रह्मण शब्देन तत्र श्रोतनिष्ठः धर्मः अयम् उपब्रह्मणं करोति इतिहासपुराणादिकं स्वीकृत्य वेदार्थनिर्णयं करोति इत्यर्थः सकलशाखागतस्य वाक्यार्थस्य अल्पभागश्रवणात् दुरवगमत्वेन तेन विना निश्चया योगात् उपब्रह्मणं हि कार्यमेव ज्ञायते किल सकल सकलशाखागतस्य वाक्यार्थस्य अल्पभागश्रवणात् दुरवगमत्वेन तेन विना निश्चया योगात् उपब्रह्मणं हि कार्यमेव आरभ्य प्रकरणं प्रतिपादयति मैत्रेयः पराशरस्य सविधे गतवान् पुलस्त्य वसिष्ठ वरप्रदानलब्ध परदेवता पारमार्थ्य ज्ञानवतो भगवतः पराशरात् तत्र पुलस्त्यः वसिष्ठश्च पराशरम् अनुगृहीतवन्तौ देवता पारमार्थ्यञ्च यथावत् वेत्स्यते भवान् इति श्लोकः पुलस्त्येन अयं श्लोकः उक्तः देवता पारमार्थ्यञ्च यथावत् वेत्स्यते भवान् इति तत्र वसिष्ठेन यदुक्तं तदपि उक्तं तेन अतः पुलस्त्य वसिष्ठ वरप्रदानलब्धः इत्युक्तं भगवता आशीर्वादः एकेनैव कृतः परन्तु वसिष्ठेन यदुक्तम् इत्यपि उक्तमस्ति अत्र अतः उभयोरपि अनुग्रहः तस्य वर्तते पुलस्त्य वसिष्ठ वरप्रदानलब्ध परदेवता परमार्थ ज्ञानवान् तत्र पराशरः तस्मात् स्वावगत वेदार्थ उपब्रह्ममिच्छन् मैत्रेयः पप्रच्छ मैत्रेय प्रतिपप्रच्छ प्रणिपद्याभिवाद्य च अस्ति किल आरम्भे अस्य पुराणरत्नम् इति नाम श्रीविष्णुपुराणस्य सोऽहमिच्छामि धर्मज्ञ श्रोतुं तत्त्वो यथा जगत् बभूव भूयश्च यथा महाभाग भविष्यति भवतः मया ज्ञातुम् इष्यते इदं जगत् कथं जातम् इदं कथं पूर्वम् आसीत् कथं भविष्यति इति पृष्टवान्
यन्मयञ्च जगद्ब्रह्मन् यतश्चैतच्चराचरं लीनमासीत् यथा यत्र लयमेषति यत्र च इति। यन्मयञ्च जगद्ब्रह्मन्, इदं जगत् यन्मयम्, यतश्च एतत् चराचरम्, इदं चराचरं यतः जातम्, यत्र लीनमासीत् यत्र लयम् एष्यति इत्यादिना अयं प्रश्नः कृतः। अत्र ब्रह्मस्वरूपविशेष तद्विभूतिभेदप्रकार तद् आराधनस्वरूप फलविशेषाश्च पृष्टाः। ब्रह्मस्वरूपविशेषः, ब्रह्मविभूतिविशेषाः, भगवद् आराधनं कथं कर्तव्यं, किं फलं, यत् सर्वं पृष्टम्। ब्रह्मस्वरूपविशेषप्रश्ने यतश्चैतच्चराचरम् इत्यंशः वर्तते। यतः एतच्चराचरम् इति, अतः निमित्तोपादानं पृष्टम्। यतः इत्यनेन निमित्तोपादानं च पृष्टम्। यन्मयम् इत्यनेन सृष्टिस्थितिलयकर्मभूतं जगत् पृष्टम्। यन्मयञ्च जगत्, जगत् सृष्टिस्थितिलयकर्मभूतं किं स्वरूपं, किमात्मकम् इति पृष्टम्। उत्तरं जगच्च सः, जगच्च सः, सः जगत्। परमात्मा, परमात्मविषये, परमात्मस्वरूपविषये निमित्तोपादान प्रश्नः कृतः। जगतः विषये कथं तस्य कार्यत्वम् इति पृष्टम्। कार्यत्वं, कार्यभूतस्य जगतः किमात्मकत्वम् इति पृष्टम्। किमात्मकत्वम् इत्यस्य किं स्वरूपत्वं, किम् अभिन्नत्वं, किं शरीरत्वम् इति अर्थद्वयमपि वर्तते। सिद्धान्तः कः इति चेत् इदञ्च तादात्म्यम् अन्तर्यामिरूपेण आत्मतया व्याप्तिकृतम्। अन्तर्यामिरूपेण आत्मतया व्याप्तिकृतम् इदं तादात्म्यम्, न तु व्याप्यव्यापकयोः वस्त्वैक्यकृतम्। व्याप्यव्यापकयोः एकवस्तुत्वप्रयुक्तम् इदं तादात्म्यं नास्ति। यन्मयम् इति प्रश्नस्य उत्तरत्वात् जगच्च सः इति सामानाधिकरणस्य यन्मयञ्च जगत् इति प्रश्नः, तस्य उत्तरं किं भवति, जगच्च सः इति उत्तरम्। यन्मयम् इति मयड् अत्र न विकारार्थः, पृथक् प्रश्नवैयर्थ्यः। यन्मयम् इत्यत्र मयट् प्रत्ययः अस्ति किल, सः मयट् प्रत्ययः विकारार्थकः नास्ति। कुतः, पृथक् प्रश्नवैयर्थ्यः, पृथक् प्रश्नः व्यर्थः किल। मयट् इत्यस्य विकारः इति अर्थः, तर्हि पृथक् प्रश्नः कुतः। यन्मयञ्च जगत् सर्वं यतश्चैतच्चराचरम् इत्यस्ति किल। यन्मयम् इति विकारार्थत्वे पृथक् प्रश्नः व्यर्थः। पृथक् प्रश्नः नाम यन्मयम् इति प्रश्नः एव व्यर्थः। यन्मयम् इति प्रश्नस्य उत्तरत्वात् जगच्च सः इति सामानाधिकरण्यस्य यन्मयम् इति मयडर्थः, मयडत्र न विकारार्थः, पृथक् प्रश्नवैयर्थ्यात्, पृथक् प्रश्नवैयर्थ्यात्। यन्मयम् इत्यत्र मयट् विकारार्थे न भवति। कुतः विकारार्थे न भवति इति चेत्, यदि विकारार्थे भवति तर्हि अयं प्रश्नः यन्मयम् इति प्रश्नः एव नापेक्षितः। आरम्भे किम् अस्ति, अत्र ग्रन्थारम्भे किम् अस्ति, यन्मयञ्च जगत् सर्वं यतश्चैतच्चराचरं लीनमासीत् यथा यत्र लयमेषति यत्र च इति उक्तं किल। अयं प्रश्नः एव नास्ति। यदि ब्रह्म व्यतिरिक्तं किमपि नास्ति इत्युच्यते तर्हि कः प्रश्नः स्यात्। ब्रह्म व्यतिरिक्तं किञ्चित् अस्ति वा, जगत् अस्ति वा इति प्रष्टव्यं। जगत् किम् अस्ति इति प्रष्टव्यं। जगत् किन्मयम् इति किमर्थं प्रष्टव्यं। यन्मयम् इति कुतः वक्तव्यं। विकारार्थे मयट् प्रत्ययः अस्ति चेत् अयं प्रश्नः एव नापेक्षितः। किं कः प्रश्नः, ब्रह्म व्यतिरिक्तं जगत् अस्ति वा इति प्रष्टव्यं, परन्तु किम् अस्ति,
यद्विकारम् इत्युक्तौ तदेव वदति अत्र श्रुतप्रकाशिकायां पृथगिति विकारार्थत्वे उपादानं पृष्टं स्यात् न च तत् पृष्टव्यं यत इति पञ्चम्यन्तपदेन उपादानस्य पृष्टत्वात् इति यतः इत्यनेन उपादानं पृष्टमस्ति यन्मयमिति व्यर्थम् तर्हि यन्मयम् इत्यनेन किं पृष्टव्यं यन्मयमिति स्थाने किं तद् अस्ति वा जगदस्ति वा पृथक् भवद्रीत्या वक्तव्यं चेत् ब्रह्मोपादानकमिदं जगत् अस्ति वा इति पृष्टव्यम् तत् किं विकारभूतम् इति न पृष्टव्यम् नापि प्राणमयादिवत् स्वार्थिकः प्राणमयः अन्नमयः प्राणमयः मनोमयः इत्यत्र प्राणमयः इत्यस्ति किल तत्र प्राणमयः इत्यत्र मयट् प्रत्ययः स्वार्थे विकारार्थे नास्ति तत्र वदति जगच्चसः इति उत्तरानुपत्तेः प्राणमयः इत्यत्र प्राण एव इत्यर्थः प्राणः इत्यर्थः तद्वत् यन्मयञ्च जगत् सर्वं यत् जगत् इति अर्थः भवद्रीत्या यत् जगत् इति पृष्टे समाधाने किं वक्तव्यं विष्णुर्जगत् इति वक्तव्यम् तयोः अभेदः किल विष्णुरेव जगत् इति वक्तव्यम् परन्तु तथा नोच्यते ज्ञायते वा प्राणमयः इत्यस्य प्राणः इत्यर्थः यन्मयम् इत्यस्य यत् इत्यर्थः यत् जगत् यदभिन्नं जगत् इति पृष्टं समाधाने किं वक्तव्यं विष्णुर्जगत् इति वक्तव्यम् परन्तु तथा नोक्तं किल जगच्च सः इत्यनेन किम् उक्तं जगत् च सः इत्यनेन सः जगदेव जगन्मयम् इति यन्मयं च जगत् सर्वं किल जगत् सः विष्णुमयम् इति अर्थे सः इति प्रयुक्तम् अतः प्राचुर्यार्थे एव अत्र कश्चित् प्रश्नः स्वार्थिकत्वपक्षे विष्णुरेव इति उत्तरं भविष्यति इति भगवता उक्तमस्ति जगच्च सः इत्यत्रापि किम् उक्तमस्ति जगत् सः विष्णुः इति किल अर्थः तर्हि कः अत्र विवक्षितांशः इति चेत् यन्मयम् इत्यत्र मयट् यदि स्वार्थिकः भवेत् तर्हि ब्रह्मव्यतिरिक्तं किञ्चित् अस्ति वा इति पृष्टं तन्मते तर्हि ब्रह्मव्यतिरिक्तं मिथ्या इति वक्तव्यं चेत् विष्णुरेव इति वक्तव्यं विष्णुभिन्नं किमपि नास्ति अत्र जगच्च सः इत्यत् जगत् स एव इति वक्तव्यं तथा तु नास्ति किल इत्यभिप्रायः ज्ञातं वा तत्प्रकृतवचने मयट् इति तत्र प्राचुर्यार्थे मयट् प्रकृतम् इत्यस्य प्रकर्षेण कृतं भूतं प्रचुरम् इत्यर्थः तत्प्रकृतवचने मयट् अन्नमयो यज्ञः शकटमयी यात्रा प्रायः शकटेन एव क्रियते इति मन्यताम् तत्र शकटमयी यात्रा अन्नमयो यज्ञः प्रायः अन्नेनैव यज्ञः निर्वृत्तः तदेव वदति कृत्सञ्च जगत् तच्छरीरतया तत्प्रचुरमेव तस्माद् यन्मयम् इत्यस्य प्रतिवचनं जगच्च सः इति सामानाधिकरण्यं जगद्ब्रह्मणोः शरीरात्मभावनिबन्धनम् इति निश्चीयते जगद्ब्रह्मणोः शरीरात्मभावनिबन्धनमिदम् अन्यथा निर्विशेषप्रतिपादनपरे शास्त्रे अभ्युपगम्यमाने सर्वाणि एतानि प्रश्नप्रतिवचनानि न सङ्गच्छन्ते तद्विवरणरूपं कृत्स्नं च शास्त्रं न सङ्गच्छते तथा च सति प्रपञ्चब्रह्मस्य किम् अधिष्ठानम् इति प्रश्नः निर्विशेषज्ञानमात्रमित्येव उत्तरं स्यात् किञ्च
इदं सामानाधिकरण्यं जगच्चसः इति अस्ति किल तत् जगद्ब्रह्मणोः एकद्रव्यत्वपरम् उभयम् एकमेव इत्येतत् परम् इति यद्युच्यते सामानाधिकरण्यं नाम समानविभक्तिर्देशः यदि स्वीक्रियते तदा सत्यसङ्कल्पत्वादिकं निखिलेय प्रत्यनीकत्वादिकं सर्वं ब्रह्मणि बाध्येत जगदभिन्नस्य इदं सर्वं कथं भवति जगत् अभिन्नस्य ब्रह्मणः सर्व अशुभास्पदं च ब्रह्म भवेत् जगतः ये धर्माः ते सर्वे ब्रह्मणि भवेयुः अतः आत्मशरीरभाव एव इदं सामानाधिकरण्यं मुख्यवृत्तमिति स्थाप्यते अग्रे स्थाप्यते अतः विष्णोः सकाशादुद्भूतं जगत् तत्रैव च स्थितं स्थितिसंयमकर्तासौ जगतः अस्य जगच्चसः अस्य जगतः स्थितिसंयमकर्तासौ संयमः नाम नाशः जगच्चसः इति संग्रहेण उक्तमर्थं परः पुराणामित्यारभ्य विस्तरेण वक्तुं परब्रह्मभूतं भगवन्तं स्वेन रूपेण अवस्थितं तत्र भगवन्तं विष्णुं किं भवति अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्टवे इत्यनेन स्वेन रूपेण अवस्थितं शुद्धस्वरूपम् उच्यते भगवतः शुद्धस्वरूपं नित्यं किल नित्यम् अनन्तरम् अविकारम् तदनन्तरं किं करोति तमेव भगवन्तं सः भगवान् हिरण्यगर्भस्य शरीरी वर्तते आत्मा वर्तते तत्र शङ्करस्यापि आत्मा वर्तते त्रिमूर्तिः उक्ता अनन्तरं त्रिमूर्ति विषये प्रस्तावः आगतः कः त्रिमूर्तिषु मूर्तित्रयमस्ति हिरण्यगर्भः विष्णुर्नाम स्वावतारः स्वापेक्षया भिन्नः नास्ति विष्णुः शङ्कररूप त्रिमूर्ति प्रधानं कालः क्षेत्रज्ञ समष्टिः क्षेत्रज्ञः समष्टिव्यष्टिरूपेण अवस्थितञ्च विष्णुं नमस्करोति तत्र श्लोकः विष्णुप्रतिपादकश्लोकः अत्र वर्तते रक्षार्थं सर्वभूतानां विष्णुत्वम् उपजग्मिवान् इति भगवान् सर्वलोकरक्षणार्थं विष्णु अवतारं स्वीकृतवान् इति तत्र ज्ञानस्वरूपम् इत्ययं श्लोकः क्षेत्रज्ञव्यष्ट्यात्मना अवस्थितस्य परमात्मनः स्वभावः ज्ञानस्वरूपम् अत्यन्त निर्मलं परमार्थतः इति अयं श्लोकः क्षेत्रज्ञव्यष्ट्यात्मना सर्वं भगवत्स्वरूपम् तत्र क्षेत्रज्ञव्यष्टि नाम वयं सर्वे तत्र किल अर्थस्वरूपेण पश्यन्तः अर्थस्वरूपेण दर्शनं भ्रान्ति इति वक्तुं शक्यते तस्मात् नात्र निर्विशेषवस्तु प्रतीतिः इदं ज्ञायते वा तत्र क्षेत्रज्ञव्यष्ट्यात्मना इत्युच्यते क्षेत्रज्ञसमष्टिः क्षेत्रज्ञव्यष्टिः इति एकमस्ति क्षेत्रज्ञसमष्टिः कुत्र भवति सर्वेपि क्षेत्रज्ञाः ब्रह्मणि सर्वेपि क्षेत्रज्ञाः ब्रह्मणि नाम चतुर्मुखे भवन्ति चतुर्मुखः एकैकं क्षेत्रज्ञमेवं उत्थाप्य सृजति इति उच्यते अतः चतुर्मुखस्य समष्टिपुरुषः इति नाम समष्टिपुरुषः इति नाम तदानीमपि तच्छरीरे वर्तमानस्य क्षेत्रज्ञस्य जीवस्य भूतसूक्ष्मपरिष्वङ्गः वर्तते भूतसूक्ष्मपरिष्वङ्गः वर्तते वा न वा इति चेत् भूतसूक्ष्मपरिष्वङ्गः स्वीक्रियते भूतसूक्ष्मपरिष्वङ्गः स्वीक्रियते भूतसूक्ष्मपरिष्वङ्गः इति नास्ति भूतसूक्ष्मपरिष्वङ्गः अस्ति वा न वा नास्ति इत्येव वक्तव्यम् परन्तु वासनाया अनुवृत्तिः न भवति किल तर्हि वासनाया अनुवृत्तिः भूतसूक्ष्मेणैव वासनाया अनुवृत्तिरिति नास्ति तत्र किमुक्तं स्वर्गादिकं प्रति गत्वा आगच्छति किल तदानीं भूतसूक्ष्मस्य परिष्वङ्गः
वर्तते इति अधिकरणं वर्तते। सृष्टेः प्राक् एते चेतनाः आसन् किल, तत्र भूतसूक्ष्मपरिष्वङ्गः अस्ति वा न वा इति तत्र नोक्तमस्ति। सर्वमपि प्रधानरूपमेव भवति किल लयदेशाय। एवं प्रधानरूपमेव भवति इति वक्तव्यमिति भाति। किञ्चित् अहम् आलोच्य वदामि। परन्तु क्षेत्रज्ञ व्यष्ट्यात्मना अवस्थितः इदानीन्तन क्षेत्रज्ञः इत्यर्थः। तदात्मना अवस्थितः परमात्मा, परमात्मा एव सर्वरूपेण अवस्थितः। तस्य स्वभावः उच्यते ज्ञानस्वरूपम्। ज्ञानस्वरूपम् अत्यन्त निर्मलं परमार्थतः किल, तदेव किल ज्ञानस्वरूपम् इत्यनेन। पूर्वं तु ज्ञानस्वरूपम् इत्यनेन चेतनस्वरूपम् उक्तम्। इदानीं तु ज्ञानस्वरूपम् इत्ययं श्लोकः इत्यस्ति। ज्ञानस्वरूपम् इत्ययं श्लोकः क्षेत्रज्ञव्यष्ट्यात्मना अवस्थितस्य परमात्मनः स्वभावः इत्यस्ति। ज्ञानस्वरूपम् अखिलं जगदेतद् अबुद्धयः अर्थस्वरूपं पश्यन्तो भ्राम्यन्ति मोहसम्भवे मोहसम्प्लवे। श्लोकद्वयमस्ति ज्ञानस्वरूपम्। तद् अग्रे अस्ति। तत्र अहं वदामि। तत्र ज्ञानस्वरूपम् इत्ययं श्लोकः क्षेत्रज्ञव्यष्ट्यात्मना अवस्थितस्य परमात्मनः स्वभावः इति अस्ति। ज्ञानस्वरूपम् अखिलं जगदेतद् अबुद्धयः अर्थस्वरूपं पश्यन्तः भ्राम्यन्ते मोहसम्प्लवे इति श्लोकः। तस्मिन् श्लोके ज्ञानस्वरूपम् इत्यनेन क्षेत्रज्ञव्यष्ट्यात्मना अवस्थितस्य परमात्मनः स्वभावः उच्यते। वस्तुतः अयमर्थः क्षेत्रज्ञव्यष्टिः नाम अस्मादृशाः क्षेत्रज्ञाः ते सर्वेपि ज्ञानस्वरूपाः, परन्तु देवमनुष्यादि अर्थस्वरूपेण दृश्यन्ते। अयमेव भ्रमः इति अस्य श्लोकस्य अर्थः। परन्तु श्लोकस्य अन्वयक्रमे एवं भवति। ज्ञानस्वरूपम् अखिलम् इत्यस्ति। अखिलं ज्ञानस्वरूपम् अखिलं चेतनवर्गम् ज्ञानस्वरूपम्। अनन्तरं किमस्ति जगत् इत्यस्ति। एतद् जगत् अखिलं एतद् जगत् ज्ञानस्वरूपम् अखिलं जगत् अखिलं एतद् जगत् ज्ञानस्वरूपम् अबुद्धयः अर्थस्वरूपं पश्यन्तः इति। इदानीं किं भवति, ज्ञानस्वरूपं जगत् इत्युक्तौ अन्वयः न भवति। जगदित्युक्तौ अन्वयः न भवति। एवञ्च कथम् अन्वयः वक्तव्यः इति चेत् ज्ञानस्वरूपम् इत्यनेन क्षेत्रज्ञव्यष्टिः उच्यते। जगत् इत्यनेन अचिन्मिश्रम् उच्यते। अचिन्मिश्रम् ज्ञानस्वरूपम् क्षेत्रज्ञव्यष्टिरूपम् व्यष्टिजातम् अखिलं व्यष्टि समूहम् अर्थस्वरूपं पश्यन्तः इति अर्थवर्णनं कर्तव्यम्। परन्तु भगवता किमुक्तं, क्षेत्रज्ञव्यष्ट्यात्मना अवस्थितस्य परमात्मनः स्वभावः इति। तर्हि परमात्मनः स्वभावः अत्र उच्यते चेत् ज्ञानशब्दस्य परमात्मा इत्यर्थः इति वक्तव्यम्। तथा उच्यते चेत् अखिलम् इति अनुबन्धं स्यात्, परमात्मनः एकत्वम्। अतः जगदिति पदमस्ति, अर्थस्वरूपं पश्यन्तः इत्यपि अस्ति।
अखिलं जगत् अर्थस्वरूपं पश्यन्तः इति एतत् तृतीयं यदि अस्माभिः परामर्श्यते क्षेत्रज्ञ समूहः इत्येव अर्थवर्णनं कर्तव्यं। बहुत्वं तत्रैव सम्भवति। अर्थस्वरूपभ्रमः अर्थस्वरूपेण भ्रमः अपि क्षेत्रज्ञपरत्वे एव सम्भवति। तर्हि परमात्मनः इति कथम् उक्तम् इति चेत् क्षेत्रज्ञद्वारा परमात्मने अन्वेति। महोदारः इति उच्यते। महाश्चासौ उदारः महोदारः इति वयं विग्रहं वदामः, परन्तु औदार्ये महत्त्वं परमसुन्दरः इति प्रयोगः गूढार्थत्वालोके तत्रापि कृतः। स्तोकनम्रः परमसुन्दरः। अनन्ताचार्येपि अयं प्रयोगः शरीरवादे कृतः। तादृशस्थले एकदेशे अन्वयः वर्तते। तद्वत् अत्रापि अखिलत्वादिकं क्षेत्रज्ञ शरीरक परमात्मा ज्ञानशब्दार्थः किल, तद् एकदेशे अन्वयति। अखिलत्वं जगत् इत्यादिकम्। अत्रापि निर्विशेषवस्तुनः प्रतीतं नास्ति। किम् अस्ति, परमात्मनः क्षेत्रज्ञ व्यष्ट्यात्मना अवस्थितस्य परमात्मनः स्वभावः सः तथैव वर्तते। ज्ञानस्वरूप क्षेत्रज्ञ शरीरकः वर्तते, तं परमात्मानं घटपट तत्र भिन्न भिन्न देवमनुष्यादि आकारेण पश्यति चेत् भ्रमः। अतः निर्विशेषप्रतीतिः नास्ति। निर्विशेष ज्ञानरूप ब्रह्माधिष्ठान भ्रम प्रतिपादन परम शास्त्रम्। इदं शास्त्रं निर्विशेष ज्ञानरूप ब्रह्माधिष्ठान भ्रम प्रतिपादन परम यदि भवति तर्हि निर्गुणस्य प्रमेयस्य शुद्धस्याप्यमलात्मनः कथं सर्गादिकर्तृत्वं ब्रह्मणोऽभ्युपगम्यते इति प्रश्नः। निर्गुणस्य अप्रमेयस्य शुद्धस्यापि अमलात्मनः कथं सर्गादिकर्तृत्वं ब्रह्मणः अभ्युपगम्यते इति। निर्विशेषस्य अप्रमेयस्य इत्यनेन ज्ञान अविषयस्य कथं कर्तृत्वम् इति पृष्टम्। समाधानं किम्? समाधानं शक्तयः सर्वभावानाम् इति अद्वैतिना वक्तव्यं, परन्तु एवम् अर्थवर्णनं न युक्तम्। निर्गुणस्य इत्यनेन गुणसामान्य निषेधः नोक्तः। यदि निर्विशेषत्वं ब्रह्मणः स्वीक्रियते तर्हि निर्गुणस्य अप्रमेयस्य इति अप्रमेयस्य इति पदं व्यर्थम्। तत्र अप्रमेयस्य इति पदं व्यर्थम्। कुतः? निर्गुणस्य इत्यनेनैव निर्विशेषत्वं सिद्धं चेत् अप्रमेयत्वम् किमर्थं वक्तव्यम्? अतः निर्गुणस्य इत्यनेन निर्विशेषस्य निर्विशेषः नोच्यते। तदेव अयम् आशयः। तर्हि सिद्धान्ते कथमर्थवर्णनं? निर्गुणस्य रजप्रभृतिगुणशून्यस्य अप्रमेयस्य इत्यनेन परिपूर्णस्य कथं सृष्टिः? शुद्धस्यापि अमलात्मनः शुद्धस्य कर्मसम्बन्ध अनर्हस्य
शुद्धस्य इत्यनेन अमलात्मनः इत्यनेन कर्मसम्बन्ध अनर्हत्वम् उच्यते। अस्तु, यथापङ्क्ति अर्थवर्णनं क्रियते। अत्र ज्ञानस्वरूपम् अखिलम् इति ग्रन्थः निर्विशेषज्ञानरूप ब्रह्माधिष्ठानक भ्रमं प्रतिपादयति। ज्ञानस्वरूपम् अखिलं जगदेतदबुद्धया अर्थस्वरूपं पश्यन्ता इति न ज्ञानस्वरूपविशेष्यक अर्थप्रकारक भ्रमः अत्र उच्यते इति अद्वैती वदति। तत्र इति वदन्ति इदं तावत् प्रकरणविरुद्धम्। निर्गुणस्य अप्रमेयस्य शुद्धस्यापि अमलात्मनः कथं सर्गादिकर्तृत्वं ब्रह्मणः अभ्युपगम्यते इति प्रश्नः। निर्गुणस्य अत्र आरम्भे पूर्वाध्याये उक्तमस्ति जुषं तमोगुणम् इत्यादिना गुणान्वयः कथितश्चेदपि निर्गुणस्य इति चोदयतः अयमभिप्रायः। गुणान्वयः सत्वरजस्तमो रूपगुणान्वयः ब्रह्मणि साक्षात् नास्ति। स्वयं ब्रह्म निर्गुणम्। निर्गुणस्य अप्रमेयस्य इत्यनेन परिपूर्णस्य इत्यर्थः। अपरिच्छिन्नस्य इत्यर्थः। परिपूर्णस्य शुद्धस्यापि अमलात्मनः नाम कर्मवश्यत्व अनर्हस्य इत्यर्थः। शुद्धस्य एवम् अर्थवर्णनं कर्तव्यम्। तत्र शुद्धः इति शब्दः वर्तते, अमलात्मा इति शब्दः वर्तते। उभयोः अर्थभेदः कः? ये कर्मवश्यता सम्बन्ध अनर्हत्वं द्वितीयपदेन उच्यते। कर्मवश्यता प्रयुक्त फलराहित्यं शुद्धशब्देन उच्यते। शुद्धस्यापि अमलात्मनः कथं सर्गादिकर्तृत्वं? तर्हि लोके सृष्ट्यादिकम् अपरिपूर्णस्य दृश्यते। सत्वरजस्तमो रूपगुणान्वितस्य भवति, कथं ब्रह्मणः भवति इति प्रश्नः। समाधानं शक्तयः सर्वभावानां सर्ववस्तूनाम् अचिन्त्यज्ञानगोचराः। अचिन्त्यज्ञानगोचरा तत्र अचिन्त्यं यज्ञानं तद्विषयाः भवन्ति। अस्माकं अथवा अचिन्त्याः ज्ञानगोचराः एवं वक्तुं न शक्यते। अचिन्त्यं यज्ञानम् अस्माकं यज्ञानं तदपेक्षया विलक्षणं यज्ञानं तद्गोचराः। अतः ब्रह्मणस्तास्तु सर्गाद्या भावशक्तयः। एकैकस्य सारः अयं वर्तते। एकैकस्य वस्तुनः शक्तिः भिन्नभिन्ना वर्तते। एकैकस्य वस्तुनः शक्तिः भिन्नभिन्ना वर्तते। ब्रह्मणः तत् शक्तिः अस्माभिः ज्ञातशक्त्यपेक्षया भिन्ना भवितुमर्हति। वयं जानीमः सुवर्णे एका शक्तिरस्ति, वर्णौ एका शक्तिरस्ति, घटे एका शक्तिरस्ति। तत्र एताः एव शक्तयः एतेषामेव भवन्ति, एतेषां न भवन्ति इति वक्तुं वयं प्रभवः न। अतः ब्रह्मणः भावशक्तयः सर्गाद्याः भवितुमर्हन्ति। भवन्ति तपतां श्रेष्ठ शक्तयः भवन्ति तपतां श्रेष्ठ। ऋषेः सम्बोधनं पावकस्य यथोष्णता। पावकस्य औष्ण्यं भवति। कुतः पावकस्य औष्ण्यं भवति? जलस्य औष्ण्यं कुतः नास्ति इति प्रष्टुं न शक्यते। तथा हि सति अद्वैतिभिः उच्यमानरीतिः अनुसृयते। निर्गुणस्य ब्रह्मणः कथं सर्गादिकर्तृत्वम् इति प्रश्नः। समाधानं किं वक्तव्यं? न ब्रह्मणः पारमार्थिकः सर्गः अपि तु भ्रान्तिपरिकल्पितः इति चोद्यपरिहारो स्याताम्। परन्तु अत्र किं पृच्छ्यते? उत्पत्त्यादिकार्यं सत्त्वादिगुणयुक्त आपरेपूर्ण कर्मवश्येषु दृष्टमिति सत्त्वादिगुणरहितस्य इत्यनेन निर्गुणस्य इति व्याख्यातम्। परिपूर्णस्य इत्यनेन अप्रमेयस्य इति व्याख्यातम्। अकर्मवश्यस्य कर्मसम्बन्ध अनर्हस्य इत्यस्ति किल? अकर्मवश्यस्य इत्यनेन शुद्धशब्दः व्याख्यातः। कर्मसम्बन्ध
अरहस्य इत्यनेन अमलात्मा इति शब्दः व्याख्यातः। कथं सर्गादिकर्तृत्वम् अभ्युपगम्यते इति चोद्यं प्रश्नः। समाधानं दृष्टसकलविसजातीयस्य ब्रह्मणः यथोदितस्वभावस्यैव जलादिविसजातीयस्य अग्न्यादेः औष्ण्यादिशक्तियोगवत् सर्वशक्तियोगः न विरुध्यते इति परिहारः। दृष्टसकलविसजातीयस्य ब्रह्मणः यथोदितस्वभावस्यैव जलादिविसजातीयस्य अग्न्यादेः औष्ण्यादिशक्तिः यथा भवति तथा सर्वशक्तियोगः न विरुध्यते इति परिहारः कृतः। परमार्थस्त्वमेवैकः इत्याद्यपि न कृत्स्नस्य अपारमार्थ्यं वदति। परमार्थस्त्वमेकः नान्योऽस्ति जगतः पते इति तत्र मन्ये परास्य स्तुतिः। तत्र त्वमेव एकः नान्यः अस्ति इत्यनेन ब्रह्म व्यतिरिक्तं सर्वं मिथ्या इति लभ्यते इति पूर्वपक्षः। अपि तु कृत्स्नस्य तदात्मकतया तद्व्यतिरेकेण अवस्थितस्य अपरमार्थ्यम् एदेव सर्वं भगवदात्मकं भवति। भगवदात्मकं भवति तद्व्यतिरेकेण अवस्थितं तावत् अपरमार्थः भवति। सत्यं ब्रह्मव्यतिरिक्तम् अपरमार्थः इति अस्माभिरपि स्वीक्रियते। कथं ब्रह्मव्यतिरिक्तत्वम् उच्यते? ब्रह्मा पृथक् सिद्ध भिन्नत्वेन व्यतिरिक्तत्वम्। सर्वं ब्रह्मणि अन्तर्गतम्। तदेव उपादयति तवेश महिमा येन व्याप्तमेतच्चराचरम्। तव एषः महिमा येन व्याप्तम् एतच्चराचरम्। चराचरम् प्रपञ्चः। प्रपञ्चः भवता व्याप्तः। अयमेव भवतः महिमा अस्माभिः व्याप्तुं शक्यते वा? येन त्वया इदं चराचरं व्याप्तम् अतः त्वदात्मकम् एव इदं सर्वमिति तदन्यः कोऽपि नास्ति। उभयमपि मेलयित्वा व्याख्यानं करोति। परमार्थस्त्वमेवैकः इति तवेश महिमा इति उभयमपि मेलयित्वा पूर्वार्धम् उत्तरार्धं च येन त्वया इदं चराचरं व्याप्तम् अतः त्वदात्मकमेव इदं सर्वमिति तदन्यः कोऽपि नास्ति। अतः सर्वात्मतया त्वमेव एकः परमार्थः। अत इदमुच्यते तवेश महिमा या सर्वव्याप्तिरिति। तव एषः महिमा या सर्वव्याप्तिः। सर्वव्याप्तिरिति भवतः महिमा। महिमा नाम अनन्य साधारणः धर्मविशेषः। सर्वव्याप्तृत्वं कस्य भवति? भगवतः एव भवति। अन्यथा तवेषा भ्रान्तिरिति वक्तव्यम्। परमार्थस्त्वमेवैकः नान्योऽस्ति जगतः पते। एतत् सर्वं तव भ्रान्तिः। तर्हि सर्वं भव दृश्यते खलु। यतः इदं सर्वं भवतः भ्रान्तिः अतः तु परमार्थस्त्वमेवैकः इति वक्तव्यं किल। पश्यतु द्वौ चन्द्रौ इति ज्ञानं भवति। तत्र कश्चित् एवं वदति यथार्थज्ञानवान् ब्रह्मविषयकज्ञानवान् ब्रह्मत्वज्ञानवान् वदति परमार्थतः एकश्चन्द्रः द्वित्वं तावत् असत्यं वदति। तद्वत् ब्रह्मणः विषये यदि एकत्वम् उच्यते ब्रह्मव्यतिरिक्तं मिथ्या इति वक्तव्यं चेत् परमार्थस्त्वमेवैकः नान्योऽस्ति जगतः पते। तवेष महिमा या भ्रान्तिः। तव एषा महिमा वर्तते तद्व्यतिरिक्तं सर्वं भ्रान्तिसिद्धम् इति वक्तव्यम्। महिमा इत्युक्ते महिमा भ्रान्ति महिमा न भवति वा? भो शुक्तौ रजतभ्रमः भवति घटे रजतभ्रमः भवति वा? भवति वा? न भवति किल। अयमेव महिमा। महिमा मही शब्दः पुल्लिङ्गः वर्तते। अयमेव महिमा भवति शुक्तेः। तथा कोऽपि न वदति लोके तदन्यदेतत्। परन्तु अयं महिमा किल। एकः भगवान् तत्र
सर्वस्य आरोपः भवति। तत्र सर्वोऽपि प्रपञ्चः आरोपितः वर्तते। साधारणविषयः वा? एकैकस्मिन् विषये अस्माकं भ्रमः भवति। शुक्तिं रजतमिति भ्रान्ता वयं, रज्जौ सर्पज्ञानं भवति। परन्तु एकत्रैव सर्वस्यापि भ्रान्तिः इत्युक्तौ साधारणविषयः नास्ति, विशेषस्य महत्त्वम्। अत इदमुच्यते तवेश महिमाया सर्वव्याप्तिरिति अन्यथा तवेशा भ्रान्तिरिति वक्तव्यम्। जगतः पते त्वमित्यादीनां पदानां लक्षणा च स्यात्। यदि भवान् ब्रह्म निर्विशेषमिति अनेन उच्यते इति वदति तर्हि जगतः पते इति अस्ति। जगतः पते इत्युक्ते जगन्निरूपितपतित्वाश्रयः, जगन्निरूपितपतित्वाश्रयः इत्यस्ति। शेषित्वमिति अस्माकं सिद्धान्ते ते पतिशब्दस्य किं व्याख्यानं कुर्वन्ति इति अन्यदेतत्। ते पतिशब्दस्य नियन्ता इत्यर्थवर्णनं कुर्वन्तु, अत्र इदानीं विचारः नास्ति। अस्माकं सिद्धान्ते पतिं विश्वस्यात्मेश्वरम् इत्यादौ पतिशब्दः शेषिपरः इति टीकायां निर्णीतं वर्तते। जगतः पते इति षष्ठीनिर्देशेन भेदो ज्ञायते। त्वम् इत्युच्यते, त्वम् नाम सम्बोध्यः इत्यर्थः। त्वम् इति शब्दस्य सम्बोध्यः इत्यर्थः। किं नाम सम्बोध्यत्वम्? वक्तृनिरुक्तभिन्नत्वं। त्वम् इत्युक्तं चेत् वक्ता भिन्नः, वक्तृभिन्नः इत्यर्थो वा? त्वम् इति शब्दस्य वक्तृभिन्नः, वक्तृभिन्नः घटोऽपि वर्तते। तस्य त्वं शब्देन चैतन्याश्रयत्वे सति वक्तृभिन्नत्वं सम्बोध्यत्वम् इति भवता व्याख्यानम्। यदि त्रयः पञ्च वा जनाः तत्र सन्ति तदानीं त्वम् इति शब्दः मया प्रयुज्यते, तर्हि सर्वेपि त्वं शब्दार्थः भवति वा? तर्हि किं विशेषणं देयते? प्रकृत वाक्यजन्य बोधाश्रयत्वेन इच्छाविषयत्वं सम्बोध्यत्वम्। यदि द्वौ त्रयः, यत् महाभागे सर्वं पठितमस्ति, प्रकृतवाक्यजन्य शाब्दबोध आश्रयत्वेन इच्छाविषयत्वम्। प्रकृतवाक्यजन्य शाब्दबोधः, इदानीं पश्यतु, अहं त्वं कुरु इति वदामि, त्वं घटमानय इति वदामि, पार्श्वे अयमपि अस्ति, तर्हि मया त्वं शब्देन भवानेव उद्दिष्टः। प्रकृतवाक्यजन्य शाब्दबोधः एतेषां भवतु न भवतु, परन्तु बोधाश्रयत्वेन मम इच्छाविषयः कः? एक एव। यूयम् इति प्रयोगः अस्ति बहवः भवतु, त्वम् इति प्रयोगकाले एक एव, तद्भिन्नाः सर्वेपि श्रोष्यन्ति चेदपि चिन्ता नास्ति। ते शृण्वन्तु अथवा मास्तु मम सम्बन्धः नास्ति इति गच्छन्तु, परन्तु एक बोधाश्रयत्वेन इच्छाविषयः इति, तादृश इच्छाविषयत्वं घटपटादौ अपि अस्ति चेत् त्वं शब्दप्रयोगः इष्टः। वेदे प्रयोगः वर्तते किल अचेतनेषु अपि त्वं शब्दप्रयोगः वर्तते। शृणोत ग्रावाणो विदुषो न यज्ञगुं शृणोत देवस्य पिता हवं मे शृणोत ग्रावाणः। शृणोत, हे ग्रावाणः शृणोत इत्युच्यते। ग्रावाणः शृण्वन्ति वा? तत्सर्वम् अस्माभिः न पृष्टं, तत्र विचारः क्रियते अर्थवादाधिकरणे, परन्तु अत्र सम्बोध्यत्वम् अस्ति, परन्तु त्वं शब्दः नास्ति इति किल। त्वं यूयं शृणोत इति योजनीयं किल। सम्बोध्यत्वम् अस्ति। विदुषो नो, भवन्तः विद्वांसः किल इत्यपि वदति। विदुषः नाम विद्वांसः इत्यर्थः। विदुषः इति द्वितीया विभक्तिः, षष्ठी वा, परन्तु अत्र विदुषः इत्यस्य हे विद्वान्, यूयं विद्वांसः नु इत्यर्थः। प्रकृतं तत्र त्वं शब्दः सम्बोध्यपरः। त्वं शब्दे अत्र स्थिते भेदः नास्ति इति कथं वक्तुं शक्यते? अहं मामेव, यदि एक एव पदार्थः वर्तते, अन्यत् सर्वम् अपरमार्थः, तर्हि अहं मामेव त्वम् इति वदामि वा?
किल अतः त्वं शब्दबलानाञ्च लक्षणा स्यात् का लक्षणा जगतस्पते इत्यस्य शुद्धचैतन्यमित्यर्थः त्वम् इत्यस्य चैतन्यमर्थः सर्वाणि पदानि मिलित्वा शुद्धचैतन्यम् अखण्डार्थं ब्रुवन्ति इत्यपि वक्तव्यम् अतः लक्षणा शब्द लक्षणा इत्यस्य व्याख्यानं कथमस्ति अधिष्ठानलक्षणादेव चैतन्ये अखण्डार्थे लक्षणा वक्तव्या भवति यतः कृत्स्नं जगत् ज्ञानात्मना त्वया आत्मतया व्याप्तत्वेन तव मूर्तं तस्मात् तदात्मकत्व अनुभव साधन योग विरहिण एतत् केवल देव मनुष्यादि रूपमिति भ्रांति ज्ञानेन पश्यन्ति इत्याह यदेतद् दृश्यते अन्यः श्लोकः यदेतद् दृश्यते मूर्तम् एतद् ज्ञानात्मनस्तव पश्यन्ति जगद्रूपमयोनेन तथा नास्ति यदेतद् दृश्यते मूर्तम् तत्र एवम् उच्यते यदेतद् दृश्यते मूर्तम् एतद् ज्ञानात्मनस्तव तदेव उच्यते कृत्स्नं जगत् ज्ञानात्मना त्वया अत्रापि त्वया इत्यनेन भगवान् विवक्षितः ज्ञानात्मना इत्यस्य ज्ञानस्वरूपेण इति नार्थः ज्ञानशरीरकेण ज्ञानस्वरूपाणि चेतनस्वरूपाणि ज्ञानस्वरूपाः ये चेतनाः तच्छरीरकेण त्वया आत्मतया व्याप्तत्वेन अतः अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणि ज्ञायते वा भगवान् क्षेत्रज्ञद्वारा अनुप्रवेशं करोति आत्मतया व्याप्तत्वेन इति पङ्क्तिः पश्यन्तु पङ्क्तिः दृश्यताम् तत्र अनेन जीवेन आत्मना अनुप्रविश्य इत्यस्ति किल अनेन जीवेन जीवशरीरकेण आत्मना स्वरूपेण इत्यर्थः आत्मना इत्यस्य स्वरूपेण इत्यर्थः मया आत्मतया अनुप्रविश्य इति आत्मना इत्यस्य स्वरूपेण इति व्याख्यानमपि अस्ति जीवशरीरकेण मया अनुप्रविश्य आत्मतया अनुप्रविश्य स्वरूपेण अनुप्रवेशः नास्ति आत्मतया अनुप्रविश्य आत्मतया व्याप्तत्वेन तव मूर्तं एतत् सर्वं भगवतः मूर्तं पूर्वमेव उक्तं किल मूर्तं नाम शरीरमित्यर्थः तस्मात् तदात्मकत्व अनुभव साधन योग विरहिणः तदात्मकत्व अनुभव साधन योगः येषां नास्ति ते किं कुर्वन्ति सर्वं देवः मनुष्यः अयं देवः अयं मनुष्यः अयं सिंहः अयं व्याघ्रः इति साधारण आकारेण पश्यन्ति किं वस्तुतः एतत् सर्वं भगवता व्याप्तं मूर्तम् एकं वस्तु पुरतः भित्तिरूपं वस्तु पश्यामश्चेत् किं द्रष्टव्यम् एतत् अन्तर्गतः चेतना आधारभूतः परमात्मा इति सर्वत्र परमात्मा द्रष्टव्यः परन्तु एतादृश योगः येषां नास्ति ते किं कुर्वन्ति इयं भित्तिः भित्तावपि जीवात्मा अस्ति इति पक्षे मया अयं रामः अयं देवदत्तः अयं योगीदत्तः अयं सिंहः अयं पश्यति उत्तरार्थं किमस्ति ज्ञानेन पश्यन्ति जगद्रूपम् अयोगिनः इति न केवलं वस्तुतः तदात्मकं जगत् देवमनुष्याद्यात्मकम् इति दर्शनमे भ्रमः ज्ञानाकाराणाम् आत्मनां देवमनुष्यादि अर्थाकारतो दर्शनमपि भ्रमः इति अत्र सर्वं जगत् भगवदात्मकम् एतत् सर्वमपि केवल अर्थस्वरूपम् घटः पटः इति दृश्यते चेत् ज्ञानस्वरूपत्वं न दृश्यते ज्ञानस्य ज्ञानस्वरूपस्य चेतनस्य अन्तर्यामीभूतः यः परमात्मा तदात्मकत्वं न दृश्यते केवलम् अयं घटः अयं पटः अयं घटः अयं पटः इति दृश्यते न केवलं वस्तुतः त्वदात्मकं जगत् देवमनुष्याद्यात्मकम् इति दर्शनमेव भ्रमः किन्तु ज्ञानाकाराणाम् आत्मनः जीवाः वर्तन्ते किल एते सर्वेपि जीवाः ज्ञानस्वरूपाः
तेषाम् अर्थाकारेण दर्शनमपि भ्रम एव। इदानीं परमात्मविषये न नोच्यते, जीवात्मविषये जीवाः सर्वे ज्ञानस्वरूपाः। विद्याविनयसम्पन्ने ब्राह्मणे गविहस्ति शुचैव शपाचके च पण्डिताः समदर्शिनः इत्यस्ति किल। निर्दोषं हि समं ब्रह्म। ब्रह्म नाम जीवः। जीवः कथं समः भवति? ज्ञानत्वेन रूपेण। सर्वत्र ज्ञानत्वमस्ति, अन्यथा देवत्वं मनुष्यत्वम् इत्यादि तारतम्यं जीवेषु भवति। जीवस्वरूपे तारतम्यं नास्ति। ये पुनः बुद्धिमन्तः, अतएव एते वदन्ति किल केचित् नित्यसंसारिणः भवन्ति इत्यत्र। ये नित्यसंसारिणः न स्वीकुर्वन्ति तेषां अभिप्रायः एवं वर्तते, नित्यसंसारिणः स्वीक्रियन्ते चेत् किमहं स्याम् इति बुद्ध्या केचित् मोक्षार्थं न प्रयतेरन् इति एकः दोषः उक्तः। अन्यः दोषः उच्यते भगवता अनुज्ञापरिहारो देहसम्बन्धः ज्योतिरादिवत् सूत्रव्याख्याने शरीरे एव दोषाः सन्ति, शरीरे एव तारतम्यं वर्तते, आत्मस्वरूपे तु किमपि नास्ति इत्युक्तम्। अत्र श्रीविष्णुपुराणश्लोकव्याख्याने आरभ्य इतः परं बहुवारम् वक्ष्यते, सर्वेपि ज्ञानत्वेन रूपेण समानाः भवन्ति इति। आत्मस्वरूपे तारतम्यं नास्ति इति। नित्यसंसारिणः वर्तन्ते इति वदन्तः किं कुर्वन्ति? किं वदन्ति? ज्ञानत्वेन रूपेण तारतम्यं भवतु, तारतम्यं मास्तु, अन्येन रूपेण अनादिकाल उपचित कर्म तस्य तादृशं वर्तते येन सः नित्यसंसारी एव भवेत् इति ते वदेयुः। ये पुनः बुद्धिमन्तः ज्ञानस्वरूप आत्मविदः सर्वस्य भगवदात्मकत्व अनुभव साधन योग योग्य परिशुद्ध मनसश्च, भगवदात्मकत्व अनुभव साधन योग अनुभव साधन भूतो यो योगः तद्योग्य परिशुद्ध मनसश्च भवन्ति। ते देवमनुष्यादि प्रकृति परिणाम विशेष शरीर रूपमिदम् अखिलं जगत् शरीरातिरिक्त ज्ञानस्वरूपात्मकं तत्शरीरञ्च पश्यन्ति इत्याह एतु ज्ञानविदः इति। एतु ज्ञानविदः शुद्ध चेतसः तेऽखिलं जगत् ज्ञानस्वरूपं पश्यन्ति। ज्ञानस्वरूपं पश्यन्ति। ज्ञानस्वरूपं वदामि। ये तु ज्ञान अर्थः उच्यते, ये बुद्धिमन्तः ज्ञानस्वरूप आत्मविदः सर्वस्य भगवदात्मकत्व अनुभव साधन योग योग्य परिशुद्ध मनसश्च ते देवमनुष्यादि प्रकृति परिणाम विशेष शरीर रूपमिदम् अखिलं जगत् शरीरातिरिक्त ज्ञानस्वरूपात्मकं तत्शरीरञ्च पश्यन्ति। ये तु ज्ञानविदः शुद्धचेतसः इत्यस्य व्याख्यानं परिशुद्धमनसः इति। तद्रूपं परमेश्वरः। तद्रूपम् इत्यस्य शरीरातिरिक्त ज्ञानस्वरूप एकक्षणं मनोविशुद्धश्च कर्मयोगेन तद्रूपं परमेश्वरः। ज्ञानस्वरूपं ज्ञानात्मकं प्रपश्यन्ति तद्रूपं परमेश्वर। ज्ञानात्मकं प्रपश्यन्ति तस्य व्याख्यानं देवमनुष्यादि प्रकृति परिणाम विशेष शरीर रूपमिदम् अखिलं जगत् ज्ञानात्मकं प्रपश्यन्ति शरीरातिरिक्त ज्ञानस्वरूपात्मकं तत्शरीरञ्च पश्यन्ति। तद्रूपम् इत्यस्य तत्शरीरं तव शरीरं वस्तुतः ज्ञानातिरिक्त शरीरातिरिक्त ज्ञानस्वरूपम्। आत्मनः ज्ञानस्वरूपः किल, आत्मनः शरीरत्वं नास्ति। ये तु ज्ञानविदः इति। अन्यथा एवं नोच्यते चेत् ब्रह्म व्यतिरिक्तं सर्वं मिथ्या, निर्विशेषं वस्तु सत्यं, तद्व्यतिरिक्तं सर्वं मिथ्या इत्येव इति कथनीयं तर्हि श्लोकानां पौनरुक्त्यं भवति, पदानां लक्षणा भवति,
पदानां लक्षणा भवति किल अर्थविरोधः भवति अर्थविरोधः नाम सामर्थ्याभावः प्रत्यक्षतः ये पदार्थाः सिद्धाः तेषां निराकरणं भवति प्रकरणविरोधः भवति पूर्वं प्रकरणविरोधः अपि उक्तः तवेष महिमा इत्यत्र प्रकरणं तु निर्गुणस्याप्रमेय ततः पूर्वं तत् निर्गुणस्याप्रमेयस्य इति प्रकरणं विरोधः शास्त्रतात्पर्यविरोधश्च शास्त्रम् इत्यनेन उपक्रमोपसंहारादिना पूर्णं शास्त्रमस्ति किल शास्त्रशब्दस्य वेदः नार्थः इदं श्रीविष्णुपुराणशास्त्रम् विष्णुपुराणस्य पुराणरत्नमित्यपि नाम किल शास्त्रतात्पर्यविरोधश्च तस्यात्तपरदेहेषु ततोऽप्येकमयम् इत्यत्र सर्वेषु आत्मसु ज्ञानैकाकारतया समानेषु सत्सु देवमनुष्यादि प्रकृतिपरिणामविशेषरूपपिण्डसंसर्गकृतम् आत्मसु देवाद्याकारेण द्वैतदर्शनम् अतथ्यम् इत्युच्यते तत्र द्वैतिनः अतथ्यदर्शिनः इत्युक्तम् द्वैतिनः अतथ्यदर्शिनः इत्युक्ते तस्यात्मपरदेहेषु ततोऽप्येकमयम् यत् विज्ञानं परमार्थो हि द्वैतिनो तथ्यदर्शिनः इत्यस्ति तत्र सर्वेषु आत्मसु ज्ञानैकाकारतया समानेषु सत्सु सर्वेपि चेतनाः ज्ञानैकाकारत्वेन समानाः समानेषु सत्सु देवमनुष्यादि प्रकृतिपरिणामविशेषरूप पिण्डसंसर्गकृतम् आत्मसु देवाद्याकारेण द्वैतदर्शनम् अतथ्यम् द्वैतदर्शनं कथं भवति सर्वं ज्ञानत्वेन रूपेण समानं वर्तते परन्तु अयं देवः अयं मनुष्यः अयं सिंहः अयं तिर्यङ् इत्यादि प्रयोगः वर्तते किल एतद्रूपेण यः पश्यति सः द्वैतदर्शी इदं द्वैतदर्शनम् अतथ्यम् सर्वं ज्ञान द्वैतदर्शनं नाम अयं मनुष्यः अयं देवः इति दर्शनं मिथ्या न भवति तत् सत्यमेव भवति तत् यथार्थज्ञानमेव भवति परन्तु आत्मानं ज्ञानैकाकारम् अयं देवः अयं मनुष्यः इति दर्शनं इति कश्चित् पश्यति चेत् तद्दर्शनं मिथ्यादर्शनं ज्ञायते वा इदं शरीरं ब्राह्मणदर्शनम् इदं शरीरं क्षत्रियदर्शनम् इदं शरीरं ब्राह्मणशरीरम् इदं क्षत्रियशरीरम् इदं वैश्यशरीरम् इति यदि गृह्णीमः तदानीं तु क्लेशः नास्ति शरीरं तु तादृशमेव वर्तते परन्तु आत्मानं अयं क्षत्रियः अयं ब्राह्मणः अयं वैश्यः इति आत्मनः विषये यदि ज्ञानं भवति तर्हि द्वैतिनो तथ्यदर्शिनः इति पिण्डगतम् आत्मगतमपि द्वैतं न प्रतिषिध्यते भगवान् कथं वदति आत्मगतं द्वैतमस्ति बहवः आत्मानः बहवः पिण्डाः शरीरमुच्यते देवमनुष्यादि विविध विचित्रपिण्डेषु वर्तमानं सर्वम् आत्मवस्तु समवित्यर्थः देवमनुष्यादि विविध विचित्रपिण्डेषु वर्तमानं सर्वम् आत्मवस्तु समवित्यर्थः यथोक्तं भगवता श्रुचैव शपाके च पंडिता समदर्शनः निर्दोषं हि समं ब्रह्म इत्यादिषु तस्यात्मपरदेहेषु सतोप्येकमयम् इति श्लोकः किल तस्य आत्मपरदेहेषु स्वपरदेहेषु सतोपि देहातिरिक्ते वस्तुनि स्वपरविभागस्य उक्तत्वात् तस्यात्मपरदेहेषु इत्युक्तम् देहातिरिक्ते वस्तुनि स्वत्वं परत्वं च उक्तम् स्वपरदेहेषु इत्युक्तं किल तर्हि देहातिरिक्तः आत्मा स्वपरदेहेषु आत्मशब्दः स्वपरः स्वदेहः परदेहः स्वस्य देहः परदेहः तर्हि देहातिरिक्तवस्तु द्विधम् स्वं परश्च तर्हि आत्मनि द्वैतं ज्ञातुं किल देहातिरिक्ते वस्तुनि स्वपरविभागस्य उक्तत्वात् देहातिरिक्तः वस्तु आत्मा स्वपरभेदः तत्र उक्तः देहे स्वपरदेहेषु इत्यनेन स्व इत्यनेन आत्मा एव विद्यते आत्मनः देहः स्वदेहः आत्मनः अन्यस्य देहः परदेहः आत्मनः इत्यस्य कोऽर्थः आत्मशब्दः स्वपरः किल
स्वदेहः परदेहः परेषां देहः मम देहः मम परेषां देहाश्च स्वपरदेहः तेषु स्वपरदेहेषु तर्हि किं भवति देहः इति कश्चित् षष्ठी निर्देशेन तदपेक्षया स्वं भिन्नं तदपेक्षया परो भिन्नः परशब्देन स्वस्य परस्य च भेदः ज्ञायते तर्हि किम् आयाति आत्मानः बहवः इति ज्ञायते देहातिरिक्ते वस्तुनि स्वपरविभागस्य उक्तत्वात् पश्यन्तु यद्यन्यस्ति परः कोऽपि मत्तः पार्थिव सप्तम तदैषाहम् अयं चान्यः वक्तुमेव अपीष्यते इति श्लोकः यद्यन्योऽस्ति परः कोऽपि इत्यत्रापि आत्मैक्यम् उच्यते इत्युक्तवान् इत्यत्रापि यद्यन्योऽस्ति परः कोऽपि इत्यत्रापि नात्मैक्यं प्रतीयते अतः यद्यन्योऽस्ति परः कोऽपि मत्तः पार्थिव सप्तमा यदि अन्यः परः कोऽपि मत्तः इत्यनेन आत्मभेदनिषेधः क्रियते इत्युक्तं पूर्वपक्षिणा तत्र सम्यक् उत्तरं दीयते यदि अत्र भेदनिषेधः इष्टः शब्दवैयर्थ्यं भवति इति पश्यन्तु यदि मत्तः परः कोऽपि अन्यः इति किल अन्वयः वक्तव्यः यदि मत्तः परः कोऽपि अन्यः इति किमर्थं वक्तव्यं यदि मत्तः अन्यः इत्येव उच्यताम् यदि मत्तः अन्यः कोऽपि स्यात् परशब्दः किमर्थः अथवा मत्तः परः स्यात् इत्युक्तौ अन्यशब्दः व्यर्थः यदि मत्तः परः कोऽपि अन्यः इति एकस्मिन् अर्थे परशब्द अन्यशब्दयोः प्रयोग अयोगात् ज्ञायते वा तत्र परशब्दः स्वव्यतिरिक्त आत्मवचनः अस्माकं मते कथं चेत् भवतां मते तु अनुभूतिः उक्ता मम मते परशब्दः स्वव्यतिरिक्त आत्मवचनः अन्यशब्दः तस्यापि ज्ञानैकाकारत्वात् अन्याकारत्व प्रतिषेधार्थः तत्र ज्ञानाकारत्वात् सर्वेषाम् आत्मनां ज्ञानैकाकारत्वात् सर्वेषाम् आत्मनां तच्छून्यत्व प्रतिषेधः अन्यशब्देन क्रियते परशब्दस्तावत् स्वव्यतिरिक्त आत्मानं वदति तत्र स्वयं भाष्यकारः अन्वयं प्रतिपाद्य शाब्दबोधं वर्णयति एतदुक्तं भवति यदि मद्व्यतिरिक्तः इत्यनेन परशब्दार्थः उक्तः परशब्दार्थः यदि मत्तः परः कोऽपि आत्मा अन्यस्यात् मदाकारभूत ज्ञानाकारात् अन्याकारोऽस्ति तदा अहम् एवमाकारः अयञ्च अन्यादृशाकारः इति शक्यते व्यपदिष्टम् न चैवमस्ति सर्वेषां ज्ञानैकाकारत्वेन समानत्वादेव ज्ञायते वा अत्र अयं श्लोकः अस्माकम् अत्यन्तम् अन्वये क्लेशकरः तेषां सिद्धान्ते परशब्द अन्यशब्दयोर्मध्ये एकशब्दः व्यर्थः इति उच्यते तव मते का गतिः इति पृष्टे अस्माकं मते परशब्दः भिन्नात्मपरः अन्यशब्दः तदाकारवत् भिन्न परः ज्ञानैकाकारवत् भिन्न परः